बृहस्पते सन्नो मित्रः संवरुणः सन्नो भवत्वजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवर्खतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणा रातहव्या सन्न इन्द्रा पूषणा वाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः स्योना पृथ्विनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्ठामयो भुवस्थान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यशिक्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमा योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्या सम्मा नमस्ते हरसे सोचिखे नमस्ते अस्वचिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे ततो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् द्वेष्टिजं च भयं दिग्महां तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं श्रेणुयाम शरदः शतं प्रब्रवाम शरदः शतमधीनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओं स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु पयः पृथिव्यां पय ओषधीः दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मयिजं मा विष्णोरराटमसि विष्णोः सप्तेस्थो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ओं सद्यो जातं प्रपद्यामि।